अथ नवरत्नम्। चिंता कापि न कार्या निवेदितात्मभि कदापीति भगवान पि पुष्टिस्थो न करिष्यति लौकिकींच गतिम्। निवेदनं तु स्मर्तव्यं सर्वथा तादृशैर्जनैः सर्वेश्वरश्च सर्वात्मा निजेच्छातः करिष्यति सर्वेषां प्रभुसंबंधो न प्रत्येकमिति स्थितिः। अतोऽन्य विनियोगेऽपि चिंता का स्वस्य सोऽपि चेत् अज्ञानादथवा ज्ञानात् कृतमात्मनिवेदनम् यैः कृष्णसात् कृतप्राणैस्तेषां का परिदेवना। तथा निवेदने चिंता त्याज्या श्री पुरुषोत्तमे विनियोगेऽपि सा त्याज्या समर्थो हि हरिः स्वतः। लोके स्वास्थ्यं तथा वेदे हरिस्तु न करिष्यति पुष्टिमार्गस्थितो यस्मात् साक्षिणो भवताखिलाः। सेवा कृतिर्गुरोराज्ञा बाधनं वा हरिच्छया। अतः सेवा परं चित्तं विधाय स्थीयतां सुखं चित्तोद्वेगं विधायापि हरिर्यत्यत्करिष्यति। तथैव तस्य लीलेति मत्वा चिन्तां द्रुतं त्यजेत्। तस्मात् सर्वात्मना नित्यं श्रीकृष्णः शरणं मम वदद्भिरेव सततं स्थेयमित्येव मे मतिः।